श्री शनैश्वराय नमः। ॐ शनैश्वराय नमः। ॐ शनये नमः। ॐ भास्करसूनवे नमः। ॐ छायासूनवे नमः। ॐ कालाय नमः। ॐ यमाग्रजाय नमः। ॐ कृष्णाय नमः। ॐ क्रूराय नमः। ॐ नीलाय नमः। ॐ नीलांबराय नमः। ॐ शुभाय नमः। ॐ शुभफलप्रदाय नमः। ॐ ग्रहराजाय नमः। ॐ मन्दाय नमः। ॐ मन्दगतये नमः। ॐ स्थिराय नमः। ॐ धीराय नमः। ॐ धर्मनिलयाय नमः। ॐ धर्मरूपाय नमः। ॐ धर्मपूजिताय नमः। ॐ शान्ताय नमः। ॐ शान्तिकारकाय नमः। ॐ ग्रहेशाय नमः। ॐ उग्राय नमः। ॐ उग्रफलप्रदाय नमः। ॐ वैभवाय नमः। ॐ सूर्यसुताय नमः। ॐ भानुजाय नमः। ॐ भीमाय नमः। ॐ भयङ्कराय नमः। ॐ पापनाशनाय नमः। ॐ पुण्यदाय नमः। ॐ पुण्यविवर्धनाय नमः। ॐ सर्वेशाय नमः। ॐ सर्वगुणसम्पन्नाय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ अनन्ताय नमः। ॐ नीलजीमूतसन्निभाय नमः। ॐ कालदृष्टये नमः। ॐ कालात्मने नमः। ॐ कालकर्त्रे नमः। ॐ कालहर्त्रे नमः। ॐ कालविभागविदे नमः। ॐ सर्वयोगविनाशकाय नमः। ॐ सर्वयोगप्रदाय नमः। ॐ अप्रकाशाय नमः। ॐ प्रकाशात्मने नमः। ॐ नित्याय नमः। ॐ निर्गुणाय नमः। ॐ गुणात्मकाय नमः। ॐ अचञ्चलाय नमः। ॐ अचलाय नमः। ॐ अव्ययाय नमः। ॐ नित्ययोगिने नमः। महाबलाय नमः। ॐ महावीराय नमः। ॐ महाकायाय नमः। ॐ महाप्रभवे नमः। ॐ महानीलाय नमः। ॐ महाग्रहाय नमः। ॐ महानिग्रहकारकाय नमः। ॐ महानुग्रहदाय नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वरोगनिवारकाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्ताभयप्रदाय नमः। ॐ भक्तानुकम्पिने नमः। ॐ शुभदृष्टये नमः। ॐ शुभफलप्रदाय नमः। ॐ दण्डधराय नमः। ॐ दण्डनायकाय नमः। ॐ धर्माधिकारिणे नमः। ॐ धर्मपालकाय नमः। ॐ त्रिलोकेशाय नमः। ॐ त्रिलोकपूजिताय नमः। ॐ त्रिलोकनाथाय नमः। ॐ त्रिलोकरक्षकाय नमः। ॐ वेदविदे नमः। ॐ वेदवेद्याय नमः। ॐ योगिने नमः। ॐ योगेश्वराय नमः। ॐ योगदाय नमः। ॐ योगफलप्रदाय नमः। ॐ भक्तिगम्याय नमः। ॐ भक्तिसाराय नमः। ॐ भक्तिसंस्तुताय नमः। ॐ शुभचारिणे नमः। ॐ शुभदायकाय नमः। ॐ नीलवाहनाय नमः। ॐ नीलपुष्पप्रियाय नमः। ॐ नीलछत्रधराय नमः। ॐ नीलाभरणभूषिताय नमः। ॐ नीलाङ्गाय नमः। ॐ नीलवपुषे नमः। ॐ नीलनेत्रायराय नमः। ॐ नीलवस्त्रधराय नमः। ॐ नीलमालाविभूषिताय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। ॐ सर्वसौभाग्यदाय नमः। ॐ सर्वसङ्कटनाशकाय नमः। ॐ सर्वशत्रुनिवारकाय नमः। ॐ सर्वपापप्रशमनाय नमः। ॐ सर्वदुःखविनाशकाय नमः। ॐ शरण्याय नमः। ॐ शरणागतवत्सलाय नमः। ॐ शान्तरूपाय नमः। ॐ शान्तिकारकाय नमः। ॐ श्री शनैश्वराय नमः। इति श्री शनिदेव अष्टोत्तरशतनामावली सम्पूर्णम्।